उत्तिष्ठ जगतां मात गायत्री परदेवते गायतां रक्षणे सक्ते पूर्वा सन्ध्या प्रवर्तते रात्रिर्गता गच्छति ब्राह्मकालः प्रत्यूषरेखा परिदृश्यतेत्य आन्ते त्वदाराधन तत्परा भूः मातः प्रसन्ना भव भक्तपाले प्रत्यूषजातपवनः प्रसरन्ति मन्दम् पद्माकरे कमलषण्डसुगन्धवाहाः माकन्दलोलमधुपास्तव कीर्तिगानाः गायत्री देवी महिते कुरु सुप्रभातम् ब्रह्माच्युतेश्वर सुरेश्वर सर्वदेवाः द्वारे वसन्ति भवदीयपदार्चनास्थाः त्वल्लोचनाञ्चलदयामभिकाङ्क्षमाणाः गायत्री देवी महिते कुरु सुप्रभातम् मुक्तावदात सुकुमारमनोहरास्ये सुस्मेरचान्द्रमनकान्तिमयूखमाले मातः समस्तजगतां करुणान्तरङ्गे गायत्री देवी महिते कुरु सुप्रभातम् श्रीविद्रुमारुणमनोज्ञमुखारविन्दे इंथिन्दिरातिगविनीलनुकेशपाशे चित्रूपिणी श्रितजनावनकल्पवल्ली गायत्री देवी महिते कुरु सुप्रभातम् हैमप्रभावविभवच्चारुमुखारविन्दे दिव्याग्निलोचनसमञ्चितफालभागे श्रीचक्रमध्यनिलये श्रुतिवाक्यगम्ये गायत्री देवी महिते कुरु सुप्रभातम् नीलप्रभाकलितशोभनदिव्यवक्त्रे चाम्पेयपुष्पपरिभाविसुनासिकाध्ये ओंकारनादविनिवेशितसुस्वराध्ये गायत्री देवी महिते कुरु सुप्रभातम् श्रीशारदाभृतवळानननव्यशोभे श्रीकारवैभवसमश्रुतिसुन्दरास्ये योगीन्द्रयोगसमधिष्ठिततत्त्वरूपे गायत्री देवी महिते कुरु सुप्रभातम् वन्दारुवृन्दवरगायकवैणिकाल्च आलापयन्ति मधुरं भवदीयगाथाः नृत्यन्ति केचन तवालयमण्डपाग्रे गायत्री देवी महिते कुरु सुप्रभातम् विप्रास्त्रये पठनपाठनलग्नचित्ता सन्ध्यामुपास्य तव दर्शनकाङ्क्षिणाश्च शिष्यैः समं जननी बद्धकरा विनम्राः गायत्री देवी महिते कुरु सुप्रभातम् आदित्यमण्डलविभासिनि लोकमातः षट्चक्रचारतनुकुण्डलिनी स्वरूपे योगीन्द्रभापचिरभावितदेव्यमूर्ते गायत्री देवी महिते कुरु सुप्रभातम् गायन्तमाशु परिरक्षितु हिमागता त्वं छन्दो जगज्जननकारिणि मातृदेवी सारस्वतं रणमयं सकलं भवत्याः नेत्रान्तकान्तकरुणा प्रश्नतं हि मातः सप्तर्षयस्त्वयि समाहितमानसाब्जेः अघ्यन्ददत्यमलसिन्धुजलं त्वदर्थे कान्ताश्च पाद्यमरविन्दपरिमलं च गायत्री देवी महिते कुरु सुप्रभातम्
प्रातश्च सान्ध्यममलं त्रिपदे त्रिनेत्रे गायत्री नामकवराद्भुतसौम्यरूपे हंसाधिवासवरवर्णिनी सुप्रभातम् मध्याह्नसान्ध्यवररूपमहः समेध्ये रुद्रात्मिके वृषभवाहन भद्रमूर्ते सावित्री नाम समुदञ्चित भव्यमूर्ते गायत्री देवी महिते कुरु सुप्रभातम् सायं प्रवृत्तरुचिरारुणसान्ध्यमूर्ते विष्णुस्वरूपिणि सरस्वती नामधेये श्रीवैनतेय खगवाहन देव्यचारे गायत्री देवी महिते कुरु सुप्रभातम् सत्त्वप्रधान परिपूर्ण विशुद्धतत्त्वे ध्यानावगम्य मुनिमानसराजहंसि सन्ध्यात्रयार्चित विभिन्न महावतारे गायत्री देवी महिते कुरु सुप्रभातम् वृन्दावने पुरवराश्रित भक्तसेव्ये श्रीसाङ्गवेदपठनालय पूर्वभागे दिव्यालये मधुरमूर्तिविराजमाने गायत्री देवी महिते कुरु सुप्रभातम् श्रीपाटली वकुलगन्धमनोहराणि नानानदीनदजलानि सुसज्जितानि स्नानार्थमम्ब तव हेमघटेषु भक्त्या उत्तिष्ठ देवी महिते कुरु सुप्रभातम् श्रीभारतीय सुजनावरमप्रपत्य त्वत्पादपद्मपरिसेवनबद्धदृष्ट्या पुष्पाणि नव्यसुरभीणि समाहरन्ति गायत्री देवी महिते कुरु सुप्रभातम् देवाज्ञना विविधवर्णसुपुष्पदामा न्यादायतेत्य कलयन्ति कलापकार्यम् श्रीचन्दनं मृगमदं च समाहरन्ति गायत्री देवी महिते कुरु सुप्रभातम् कस्तूरिकामकरपत्रकपोलशोभा श्रीकुङ्कुमाङ्कितमनोज्ञसुफालभागा त्वां देवी कच्चनलमनोहरलोचनाभा गान्धर्वयौवतमेदं समलं करोतु मञ्जीरमञ्जुलपदाब्जमतीव भक्त्या लाक्षरसेन नवरञ्जितमेव कर्तुं त्वत्सन्निधौ नववधो जनयेशासै गायत्री देवी महिते कुरु सुप्रभातम् काश्मीरिकाकलितमम्बगवां हि दुग्धं द्राक्षेक्षुदाडिमरसः परिकल्पितास्ते पानीयदेव्यमधुराणि सुगन्धिनानि संसज्जितानि सकलानि प्रसीद मातः येलालवङ्गघनसारमृगे मदात्तम् मुक्ताफलक्रमुकचूर्णविशिष्टमेतत् ताम्बूलमन्त्रपरिकल्पितमेव भक्ते गायत्री देवी महिते कुरु सुप्रभातम् श्रीकाञ्चीपुरचन्द्रशेखर यतीन्द्रकामकोटिस्थितः सृजेरिवरशारदार्चनकलापारज्ञतः शङ्करः त्वत्पादाङ्कितमानसः प्रथितगायत्री महापीठपो विद्याशङ्कर भारतीयतीवरस्त्वं
गणपतिगुरुदेवो दत्तपीठाधिवासो महिषपुरनिवासो भक्तकल्पद्रुमश्च सुजनगणसुधर्मा सच्चिदानन्दनामा कलयति मधुरं ते तत्त्वमात्मान्यनन्तम् सत्त्वात्मिके सकलमन्त्रनिधानभूते तच्छब्दभावमयि तत्त्वमसीति वाक्ये बुद्धिप्रचोदनविधानचिदाकृतेः गायत्री घातरिह पालय जीवलोकम् तत्त्वः परं सकलये भुवि लोकमातः त्वद्दिव्यमन्त्रजप एव परः परस्मात् मन्मानसाम्बुजमिदं तव पीठमास्ता आत्मानुसङ्गतिमुदं मम देहि मातः श्रीवत्सगोत्रसञ्जातचन्द्रशेखरशर्मणा गायत्री सुप्रभाताख्यं प्रणतं लोकशान्तये गायत्री सुप्रभातं च यः पठेत् शृणुयादपि शान्तिमाप्नोति सौख्यं च गायत्री करुणामृतम् जयतु जयतु देवी सर्वदेवात्मभूता जयतु जयतु माता सर्वमाङ्गल्ययुक्ता जयतु जयतु भक्तत्राणनित्यानुरक्ता जयतु जयतु गायत्री सदा लोकमातो मङ्गलं गायत्री जननी पञ्चशीर्षविभासिनी मङ्गलं षट्कुक्षे माताक्षरे त्रिपदे सदा मङ्गलं सावित्री देवी चतुर्विंशत्यक्षरे चन्द्रसंयुतरत्नमकुटे मङ्गलं च सरस्वती मङ्गलं प्रणवस्वरूपिणी नैगमार्थविहारिणी कर्मसाक्षिणी धर्मरक्षिणी मङ्गलं परदेवते मङ्गलं सुद्बुद्धिदायिनी ध्यानमन्दिरवासिनी सर्वचैतन्यप्रदायिनी मङ्गलं रसरूपिणी भक्तजनतानुतिविनोदिनी नादबिन्दुकलात्मिके मङ्गलं तव सुप्रसन्ने रक्ष मां